ॐ भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्नाद्यायाददे आयङ्गोः पृच्छ्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः त्रिकुंशर्धावपि राजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः यत्वा क्रुद्धः परोवपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यङ्गी महोधरणी महो अद्य तिष्ठतो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिज इह वायुमती जलशयनी स्वयं धाराजा सत्यन्तो परिमेदिनी सोपरिदत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात् शृण्वन्तु श्रोणाममृतस्य गोपां पुण्यामस्या उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनाकुं हविषा यजामः त्रेधा विष्णुरुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणैतिश्रव इच्छमाना पुण्यश्लोकं यजमानाय कृण्वति स्यो न पृथिवी भवान् रक्षरा निवेशनी यच्छा नः शर्म सप्रथाः अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां माता मेदिनी महता मही सावित्री गायत्री जगत्युर्वे पृथिवी बहुला विश्वा भूता कतमा काया सा सत्येत्यमृतेति वसिष्ठः सक्त्वमिवतिद उना पुनन्तो यत्र धीरा मनसा वाचमक्रता अत्र सखाय सख्यानि जायते भद्रेषां लक्ष्मीर्निहिताधिवाची ॐ शान्तिः शान्तिः शान्तिः।